प्रथमतः सर्व बंधुभ्यो नमो नमः। अद्य समग्र कृषक जातेः उड्र राज्यस्य उत्कलस्य कलिंगस्य कोसल राज्यस्य कृषक जातेः मुख्यतः ओडिशा राज्यस्य पश्चिम ओडिशायाः पवित्र गणपर्व नुआखाई नवान्न अर्थात अद्य नवान्न नव अन्न नवान्न नव अन्न पक्क इत्वा पाचयित्वा स्वयं स्वयं इष्टदेवी परि समर्पणं कुर्वन्ति। ततः गृहस्य प्रधानः अर्थात मुखिया परिवारस्य सर्व सदस्य मध्ये नवान्न बंटनं करोति। ततः अग्रजाः अनुजेभ्यो शुभेच्छा ज्ञापनं कुर्वन्ति। ततः अनुजाः अग्रजेभ्यो नमस्कारं कुर्वन्ति। परिवारस्य सर्व सदस्याः परस्परं प्रति नमस्कारं कृत्वा स्नेह श्रद्धा आशीर्वाद आदि परस्परं प्रदानं कुर्वन्ति। ततः ग्रामस्य सर्वजनाः परस्परं जाति विशेषं जानन्तः सर्वे पूर्वं शत्रुता परित्यज्य सर्वे बंधुतापूर्णे मित्रतापूर्णे स्वच्छ मने परस्परं आलिंगनं कुर्वन्ति, नमस्कारं कुर्वन्ति, शुभेच्छा प्रदानं कुर्वन्ति, आशीर्वादं प्रदानं कुर्वन्ति। अतः अद्य कृषक जातेः पवित्र गणपर्व नुआखाई न केवलं नवान्नम अपितु
एतत् पर्वं समग्र विश्वं भाईचारा मित्रता ऐक्यः दृश्यमानं करोति। एषः पर्वः परस्पर मध्ये जाति विशेषं जानन्तः पूर्वं शत्रुता परित्यज्य नवीन संपर्कः स्थापनं कार्यार्थम् एकः समुचित समयः। अतः एतत् नुआखाई पर्वः सर्वश्रेष्ठ पर्वः कथ्यते। अद्य आबालवृद्धवनितां समग्र कृषक जातेः समग्र ओडिशा राज्यस्य कोसल राज्यस्य ओडिशा पश्चिमांचलस्य समग्र आबालवृद्ध वनिता मध्ये एकः आनन्दोल्लासं दृश्यमानं भवति। सर्वे बहु दूरान्तरात् बहु दूरात् स्वयं मातृभूमिम् आगच्छन्ति। परिवारे एकः आनन्दोल्लास अर्थात आनंद उल्लास दृश्यमान भवति। अतः अद्य इदं नुआखाई पालनं वयं सर्वे कुर्मः। अद्य जनाः स्वयं इष्टदेवीं नवान्नम् अर्पणं कुर्वन्ति। यथा माता समलाई, माता सुरेश्वरी, माता रामचंद्री इत्यादि सर्वे जनाः मिलित्वा विभिन्न कार्यकर्माणि कुर्वन्ति। मंचोपरि विभिन्न कार्यकर्माणि कुर्वन्ति। यथा नाटकानि इत्यादि जनानां मनोरंजनार्थं लोकानां मध्ये आनंद उल्लास स्थापनार्थं अद्य पर्वः नुआखाई कृषक जातेः एकः बलिष्ठ पर्वः।
कृषकाः तेषां फसलस्य अधिकतमम् अमलार्थे सर्वकृषकाः प्रसन्नता भवन्ति। स्वयं परिवारस्य भरणपोषणार्थं माता इष्टदेवीं प्रार्थनां कुर्वन्ति। अतः अद्य अहम् आनन्दप्रधानः समग्र कृषकेभ्यो नमो नमः करोमि। कारणं कृषकाः समग्र विश्वम् अन्नं ददान्ति। अन्न विना जीवनं वृथा भविष्यति। अन्नं विना जीवनं वृथा। अन्नं विना सजीवाः मा जीवन्ति। अतः कृषकस्य सम्मानं वयं सर्वे कुर्मः। अपि तु सर्वे कृषकेभ्यो सम्मानं कुर्वन्तु। कृषकं सम्मानं कुर्वन्तु। कृषकान् अपि सम्मानं कुर्वन्तु। पुनश्च अद्य पवित्र नुआखाई गणपर्व उपलक्ष्ये अहम् आनन्दप्रधानः केन्द्र च राज्य सरकारं प्रति एकः आवेदनम् अस्ति। केन्द्र सरकारः च राज्य सरकारः कृषकाणाम् उन्नति मार्गे सदैव दृष्टि करोतु। कृषकस्य मङ्गलं करोतु। कारणं कृषकं विना कश्चित् राष्ट्र कृषकं विना कश्चित् राष्ट्रः मा तिष्ठति। अतः सर्वकारः कृषकस्य मङ्गलार्थं कृषकस्य उन्नतेः धान्यस्य तण्डुलस्य मूल्यनिर्धारणं वृद्धिः करोतु। समुचितमूल्यं कृषकान् प्रदानं कुर्वन्तु। फलेन सर्वकृषकाः सुखेन जीवनयापनं करिष्यन्ति। कुर्वन्ति। कृषकस्य सम्मान विना कश्चित् राष्ट्रः मा समृद्धिः भविष्यति। कारणं कृषकः देशस्य मेरुदण्डः। कृषकाः देशस्य मेरुदण्डः। कृषकः देशस्य अर्थनीतिक्षेत्रे
बहुत परिमाणे अधिक परिमाणे जगदानं कुर्वन्ति। अतः कृषकाः महान् भवन्ति। कृषकाः सर्वश्रेष्ठाः। कृषकस्य समानं करणीयम्। फलेन ओडिशा राज्यस्य गौरवः वृद्धिः भविष्यति। देशस्य गौरवः वृद्धिः भविष्यति च। एकः अनुरोधः करोमि, कृषकान् सर्वे सम्मानं करोतु च। कृषकस्य मानहानिं मा करोतु। कृषकाः देशस्य मेरुदण्डः। तेषां विना समग्र देशे समग्र राज्ये सर्वजनाः उपवासं कुर्वन्ति। अतः कृषकाः सर्वश्रेष्ठाः भवन्ति। अतः धानस्य वा तण्डुलस्य मानवृद्धिः करोतु। मानवृद्धिः करणीयं, मूल्यवृद्धिः करणीयं। फलेषु कृषकाः समुचितमूल्यं प्राप्नोतु। इति मम वाणी। पुनश्च नुआखाई जोहार। जयतु जगन्नाथं, जयतु कृषकं। धन्यवादः।